श्री श्रीराजराजेश्वरीचूर्णिका श्रीमत्कमलापुरकनकधराधरवरनिरुपमपरमपावन मनोहरप्रान्ते सरसिजभवोपमविश्वम्भरामरवर्गनिर्गलसत्सम्भ्रम पुङ्खानुपुङ्खनिरन्तरपठ्यमाण निखिलनिगमागमशास्त्रपुरेणेतिहासकथानिर्मलनिनादसमाक्रान्ते तत्र प्रवर्धितमन्दारमालूरकर्णिकारसिन्धुवार खर्जूर कोविदार कदळी मातुलुङ्ग नारङ्ग लवङ्गबदरी चम्पकाशोकमधूकपुन्नागागरुचन्दननागकरुवकमरुवक एला द्राक्षा मल्लिकामालती माधवीलता शोभायमानपुष्पितफलितललितविधवनतरुवाटिका मध्यप्रदेशे शुकपिकशारिकानिकरचकोरमयूरचक्रवाकबलाकभरद्वाज पिङ्गलटिड्ठिबगरुडविहङ्गकुलायन कोलाहलारव परिपूरिताशेब्त्र सुधारसोपमपाय परिपूर्ण कासारतटाकस्फुटाकलितारविन्द कुमुदेम् क्रवाककारण्डवप्रमुखजलजाण्डजमण्डलीशोभायमाने नन्दनवनकृतबहुमाने चारुचामीकररत्नगोपुरप्राकारवलयिते सुललिते सुस्निग्धविराजित पद्मरागोफलभरगजात नूतननिर्मित प्रथममण्ठपद्वितीयमण्डपान्तराळमण्डपमूलमहामण्डपस्थाने शिल्पिशास्त्रप्रधाने खचितवज्रवैडूर्यमाणिक्यगोमेदकपद्मरागमरकतनीलमुक्ता प्रवाळाख्यनवरत्नतेजोविराजितबिन्दुत्रिकोण दशारयुग्मन्वन्तराष्ठदल षोडशदल चतुर्द्वारयुत भूपुरत्रयश्रीचक्रस्वरूपभद्रसिंहासनासीने सकलदेवताप्रधाने चरणाङ्गुलीनखमुखरुचिनिचयपराभूततारके श्रीमण्माणि क्यमञ्जीरञ्जितश्रीपदाम्बुजद्वये अद्वये मीनकेतनमणितो नीरविलासविजयी जङ्घायुगले कनकरम्भास्थम्बजृम्भितोरुद्वये कन्दर्पः बबिम्बे कुचभारनम्रद्दृष्ठावलग्नविभूषितकमनीय काञ्चीकलापे दिनकरोदयावसर अर्धविकसितारविन्दकुड्मलतुल्यनाभिप्रदेशे रोमराजीविराजितवणित्रयीभासुरकरभोदरे जम्भासुररि कुम्भिकुम्भसमुज्झुम्बितः शातकुम्भकुम्भायमान सम्भावितपयोधरद्वये अद्वये, अद्वये। ग्लोपुतकुचकलशकक्षद्वयारुणारुणितसूर्यपुटाभिधानपरिधाननिर्मितमुक्तामणिप्रोत कञ्चुकविराजमाने कोमलतरकल्पवल्लीसमानपाशाङ्कुशवराभयमुद्रामुद्रितकङ्कण झण झणकारविराजितचतुर्भुजे त्रैलोक्यजैत्रयात्रागमनसमनन्तरसङ्गतसुरवर कनकगिरीश्वरकरबद्ध मङ्गलसूत्र त्रिरेखाशोभितकन्धरे नव प्रवाळपल्लवपक्वबिम्बफलादरे निरन्तरकर्पूरताम्बूलचर्वणारुणितरधनपङ्क्तिद्वये चम्पकप्रसूनतिलपुष्पसमाननासा पुटाग्रोदञ्चितमौक्तिकाभरणे कर्णावतंसीकृतेन्दीवरविराजितकपोलभागे अरविन्ददळसदृशभीर्घलोचने कुसुमशरकोदण्डलेखालङ्कारी मनोहारि भ्रूलतायुगले बालप्रभाकर पद्मराग सुरचिर पद्मरागमणिनिकराकार सुरचिररुचिमण्डल कर्णकुण्डलमण्डितगण्ड भागे सुललिताष्टमी सुललिताष्टमीचन्द्रलावण्यललाटफलके कस्तूरिकातिलके हरिनीलमणि द्विरे पावळीप्रकाशकेशपाशे कनकाङ्गदहारकेयूरनाविदायुधभूषाविशेषाद्ययुतस्थ सौधामिनी स्थिरीभूतसौधामिनीतुलितललितनूतनतनूलते काश्यपात्रिभरद्वाजव्यासपराशरमार्कण्डेय विश्वामित्रकण्वकपिलगौतमगर्गपुलस्त्यागस्त्यादिसकलमुनिमनोऽध्येय ब्रह्मतेजोमये चिन्मये

घोटलाट वराट मराट करनाट भोज कुरु गांधार विदेह विदर्भ विज्रुंब बाह्लि बर्बर केरल केकय कोसल शूरसेनच्छवनटङ्कण कोङ्कण मत्स्यमाध्व सैन्धव गांधार गान्धार बद्राशी ऐन्द्रगिरी नागपुरी घण्टानगरी उत्तरगिर्याख्य षट्पञ्चाशद्देशाधिशाधिगन्धर्व हेशारवसिन्धुसिन्धूरहित्कारवरथाङ्गक्रेङ्कार भेरीझङ्कार मद्धळध्वनि हुङ्कारयुक्तचतुरङ्गसमेत

प्रदक्षिणनमस्कारस्तोत्र पारायणसन्तोषितस्वान्तसन्तत वरप्रदानशीलेषु शीले रम्भोर्वशी मेनकातिलोत्तमा हरिणी घृताची धिमिन्धिमितचित्रोपचित्रनर्तनोल्लासावलोकनप्रिये कृत्तिवासः प्रिये भण्डासुरप्रेषिता खण्डबलर्दोर्दण्डरक्षो मण्डली खण्डनेनिजकर पल्लवाङ्गुलीयकादिमस्य कूर्मवराह नारसिंह वामन परशुराम श्रीराम बलराम श्रीकृष्णकल्काख्यनारायण दशावतारहेतुभूते हिमवत्कुलाचलराजकण्ये सर्वलोकमान्ये कोटिकन्दर्पलावण्यतारुण्यकनकगिरीश्वरत्यागराजवामपार्श्वद्वये त्रिभुवनेश्वरी सर्वप्रदायिनी श्रीविद्याधीशरचितचूर्णिकाश्रवणपठणानन्दिनाम् सम्प्राप् आयुरा, विद्या पौत्र सकल युरारोग्यसौन्दर्य प्रदे त्रिभुवनेश्वरी श्रीमत्कमलाम्बिके पराशक्ते मातः नमस्ते, नमस्ते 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 पाहि माम् पाहि माम् पाहि माम् देवितुभ्यम् नमो देवितुभ्यम् नमः मुक्ता विद्रुमहेमकुण्डलधरा सिंहाधिरूढा शिवा रक्ताम्भोजसमानकान्तिवदन श्रीमत्किरीटान्विता मुक्ता हेमविचित्रहारकटकैर्पीताम्बरा शङ्करी भक्ताभीष्टवरप्रदानचतुरा मां पातु हेमाम्बिका इति श्री श्रीराजराजेश्वरी चूर्णिका